ह्रीं ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वदा। श्रीं वाग्देवतायै स्वाहा फालं मे सर्वदावतु। ॐ ह्रीं सरस्वत्यै स्वाहा इति श्रोत्रे पातु निरन्तरम्। ॐ श्रीं ह्रीं भगवत्यै स्वाहा नेत्रयुग्मं सदावतु। ऐं ह्रीं वाग्वादिन्यै स्वाहा नासां मे सर्वदावतु। ॐ ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा चोष्ठं सदावतु। ॐ ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिं सदावतु। ऐं इत्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीः सदावतु। ॐ ह्रीं